ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथाष्टचत्वारिंशोऽध्यायः। श्रीशुक उवाच अथ विज्ञाय भगवान् सर्वात्मा सर्वदर्शनः सैरन्ध्रिया कामतप्ताया प्रियमिच्छन् गृहं ययो महारूपस्करैराढ्यं कामोपायोपवृङ्गिता मुक्ता दामपताकाभिर्विता नाशयनासनैः धूपैः सुरभिर्दीपैः स्रग्गन्धैरपि मण्डिता गृहं तमायान्तमवेक्ष शासना सद्या समुत्थाय हि जात सम्भ्रमा यथोपसङ्गम्य सखे विरच्युतां सभाजयामास सदासनादिभिः तथोद्धवः साधुतया विपूजितोऽन्यसीददुर्व्यामविमृश्य चासना कृष्णोऽपि तूर्णं शयनं महाधनं विवेशलोकाचरितान्यनुव्रतः सामज्जनालेपदुकूलभूषण स्रग्गन्धताम्बूलसुधासवादिभिः प्रसादितात्मोपससार माधवं सव्रीडलीलोस्मितविभ्रमेक्षितैः आहूय कान्तां नवसङ्गमर्या विशङ्कितां कङ्कणभूषिते करे प्रगृह्य शय्यामधिवेश्य रामया रे मेनुलेपार्पणपुण्यलेशया सस्तथाक्ष्णोर्जिघ्रन्त्यनन्तचरणेन रुजो मृजन्ति सानङ्गताप्तकुचयोरुरसस्तथाक्ष्णोर्जिघ्रन्त्यनन्तचरणेन रुजो मृजन्ति दोर्भ्यास्तनान्तर्गतं परिरव्यकान्तमानन्दमूर्तिमजहादति दीर्घताप शैवं कैवल्यनाथं तं प्राप्य दुष्प्रापमीश्वरा अंगरागार्पणेनाहो दुर्भगे दमयाचता आहोस्य
आहोस्यतामिह प्रेष्ठादिनानि कतिचिन्मया रमस्वनो सहे त्यक्तुं सङ्गं ते ब्रूहि क्षणा तस्मै कामवरं दत्त्वा मानयित्वा च मानदः सहोद्धवेन सर्वेषा स्वधामागमदर्चिता दुराराध्यं समाराध्य विष्णुं सर्वेश्वरेश्वर यो वृणीते मनोग्राह्यामसत्त्वात् कुमनीष्यसौ अक्रूरभवनं कृष्णः सह रामोद्धवः प्रभुः किञ्चित् चिकीर्षयन् प्रागादक्रूरः प्रियकाम्यया सा तान्नरवरश्रेष्ठा नाराजवीक्ष्य स्वबान्धवान् प्रत्युत्थाय प्रमुदिता परिस्वद्याभ्यनन्दत ननाम कृष्णं रामं च सातैरप्यभिवादितः पूजयामास विधिवद कृतासन परिग्रहान् आदावने जनीरापो धारयन् शिरसा नृप अर्हणीनाम्बरैर्दिव्यैर्गन्धस्रगभूषणोत्तमैः अर्चित्वा शिरसा नम्या पादावङ्कगतौ मृजा प्रश्रयावनतो क्रूरः कृष्णरामावभासत दृष्ट्या पापो हतः कंसः सानुगो वामिदं कुला भवद्भ्यामुद्धृतं कृच्छ्रा दुरन्ताच्च समेधिता युवां प्रधानः पुरुषो जगद्धेतु जगन्मयो भवद्भ्यां न विना किञ्चित् परमस्ति न चापरा आत्मसृष्टाभिदं विश्वामन्वाविश्य स्वशक्तिभिः हीयते बहुधा ब्रह्म श्रुतप्रत्यक्षगोचरा यथा हि भूतेषु न चराचरेषु मह्यादयो योनिषु भान्ति नाना एवं भवान् केवलयात्मयोनिष्वात्मात्मतन्त्रो बहुधा विभाति सृजत्यथो लुम्पसि पासि विश्वं रजस्तमः सत्त्वगुणैः स्वशक्तिभिः नापद्यसे तद्गुणकर्मभिर्वा ज्ञानात्मनस्ते क्वच बन्धहेतुः देहाद्युपाधेरनिरूपितत्वा भवो न साक्षान्न विदात्मनः स्यात् अतो न बन्धस्तव नैव मोक्षः स्यातां निकामः त्वयि नो विवेकः त्वयोदितोऽयं जगतो हिताय यदा यदा वेदपथः पुराणः बाध्येत पाखण्डपथैरसद्भिस्तदा भवान् सत्त्वगुणां बिभर्ति
सत्वं प्रबोध्य वसुदेवगृहेऽवतीर्णा स्वांसेन भारमपनेतुमिहासि भूमे अक्षौहिणी शतवधेन सुरेतरांस राज्ञाममुष्य च कुलस्य यशो वितन्वा अद्येष नो वसतयः खलु भूरिभागायः सर्वदेव पितृभूतनृदेवमूर्तिः यत् पादशौच सलिलं त्रिजगत् पुनाति सत्वं जगद्गुरुरधोक्षजया प्रविष्टः कः पण्डितस्त्वदपरं शरणं समीयात् भक्तः प्रियादृतगिरः सुहृदः कृतज्ञात् सर्वान् ददाति सुहृदो भजतोऽभिकामानात्मानमप्युपचयापचयौ न दृष्ट्या जनार्दन भवानिह नः प्रतीतो योगेश्वरैरपि दुरापगते सुरेशैः छिन्द्यासुनः सुतकलत्रधनाप्तगेहा देहादिमोहरसना भवदीयमाया श्रीशुक उवाच इत्यर्चिता संस्तुतश्च भक्तेना भगवान् हरिः अक्रूरं सस्मितं प्राह गीर्भिः सम्मोहयन्निव श्रीभगवानुवाच त्वं नो गुरो पितृव्यश्च श्लाघ्यो बन्धुश्च नित्यदा अयं तु रक्षा पोष्या चानुकम्प्या प्रजा हि वः भवद्विधा महाभागा निसेव्या अर्हसत्तमा श्रेयसकामैर्निभिर्नित्यं देवा स्वार्था न साधवः नायं मया नितीर्थानि न देवामृच्छिला मया ते पुनन्त्युरुकालेन दर्शनादेव साधवः स भवान् सुहृदां वै न श्रेयान् श्रेयश्चिकीर्षया जिज्ञासार्थं पाण्डवानां गच्छस्व त्वं गजाह्वया पितर्युपरते बाला सह मात्रा सुदुःखिता आनीता स्वापुरं राज्ञा वसन्ता इति शुश्रुमा तेषु राजाम्बिका पुत्रो भ्रातृपुत्रेषु दीनधीः समो न वर्तते नूनं दुष्पुत्रवशकोन्धकृत समो न वर्तते नूनं दुष्पुत्रवशगोन्धकृदृक् गच्छ सा जानीहि तद्वृत्ता मधुना साध्व वा विज्ञाय तद्विधास्यामो यथा संसुहृदां भवेत् त्यक्रूरं समादिश्य भगवान् हरिरीश्वरः संकर्षणोधवाभ्यां वै तथा स्वभवनं ययौ स्वस्ति श्रीमद्भागवते
श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अष्टचत्वारिंशोऽध्यायः। त्रैकोनपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच सा गत्वा हस्तिनपुरं पौरवेन्द्रयशोऽङ्किता ददर्श तथाम्बिकेया सा भीक्ष्वं विदुरं पृथा सह पुत्रं च बाह्लीकं भारद्वाजं स गौतमा कर्णं सुयोधनं द्रोणीं पाण्डवान् सुहृदोपरान् बदुपसंगम्या बन्धुभिर्गान्धिनी सुतः पृष्ठस्तै सुहृदवार्तां स्वयं चापृच्छदव्यया उवास कतिचिन्मासा राज्ञा वृत्ता विविशया दुष्टजस्याल्पसारस्य खलच्छन्दानुवर्तिनः तेज ओजो बलं वीर्यं प्रश्रयाधीश्च सद्गुणान् प्रजानुरागं पार्थेषु नासहद्भिश्चिकीर्षिता कृतं चाधातराष्ट्रैर्यद्गरदानाद्यपेशला आचख्यो सर्वमेवास्मै पृथा विदुर एव च भ्रातरं प्राप्तामक्रूरमुपसृत्यताम् उवाच जन्मनिलयं स्मरन्त्यश्रुकलेक्षणा अपि स्मरन्ति नः सौम्या पितरौ भ्रातरश्च मे भगिन्यो भ्रातृपुत्राश्च जामयः सख्य एव च भ्रातृयो भगवान् कृष्णः शरण्यो भक्तवत्सलः मैत्री सुसेया स्मरति रामश्चाम्बुरुहे क्षणः सापत्नमध्ये सूचन्तीं वृकाणां हरिणीमिव शान्तयिष्यति मां वाक्ये पितृहीनाश्च बालकान् कृष्ण कृष्ण महायोगेन विश्वात्मन विश्वभावना वन्नां पाहि गोविन्द शिशुभिश्चावसीदति नान्यत्तव पदाम्भोजा पश्यामि शरणं नृणाम् दिव्यता मृत्यु संसाराधीश्वरस्यापवर्गिकान् नमः कृष्णाय शुद्धाय ब्रह्मणे परमात्मने योगेश्वराय योगाय त्वामहं शरणं गता शुक उवाच इत्यनुस्मृत्य स्वजनं कृष्णं च जगदीश्वरा दारुरदुःखिता राजन भवतां प्रापितामही समदुःख सुखो क्रूरो विदुरश्च महायशः सान्त्वयामास तु कुन्तीं तत्पुत्रोत्पत्तिहेतुभिः यास्यन् राजानमभ्येत्य विषमं पुत्रलालसा अवधसुहृदां मध्ये बन्धुभिः सौहृदोदिता अक्रूर उवाच ओहो वैचित्रवीर्यत्वं कुरूणां कीर्तिवर्धना भ्रातर्युपरते पाण्डवावधुना सनमास्थितः धर्मे
धर्मेण पालयन्नुर्वीं प्रजाशीलेन रञ्जय वर्तमाना समासेषु श्रेया कीर्तिमवाप्स्यसि अन्यथा त्वाचरन् लोके गर्हितो यास्यसि तमः समत्ते वर्तस्व पाण्डवेष्वात्मजेषु च देह चात्यन्त संवासः कर्हिचित् केनचित् सह राजन् स्वेनापि देहेन किमु जायात्मजातिभिः एकः प्रसूयते जन्तुरेक एव प्रलीयते एको नु भुङ्क्ते सुकृतामेक एव च दुष्कृता अधर्मोपचितं वित्तं हरन्त्यन्येऽल्पमेधसः सम्भोजनीयापदेशे जलानि वा जलौकसः स्नाते यान धर्मेण स्वबुद्ध्या तमपण्डिता ते कृतार्थं गृह्णवन्ति प्राणाराय सुतादयः स्वयं किल विषमादाय तैस्त्यक्तो नार्थको विदः असिद्धार्थो विसन्त्यन्तं स्वधर्माभिमुखस्तमः समान् लोकामिमं राजन् स्वप्नमाया मनोरथा वीक्षायं यात्मनात्मानं समः शान्तो भव प्रभो धृतराष्ट्र उवाच यथा वदति कल्याणीं वाचं दानपते भव दानया न तृप्यामि मर्त्या प्राप्य यथामृता तथापि सुनृता सौम्या हृदि न स्थीयते चले पुत्रानुराग विषमे विद्युः सौदामणि यथा ईश्वरस्य विधिं को नु विधुनोत्यन्यथा पुमान् भूमेर्भारावताराय योऽवतीर्णो यदोः कुले यो दुर्विमर्शपथया निजमाययेदान् सृष्ट्वा गुणान् विभजते तदनु प्रविष्टः तस्मै नमो दुरवबोध विहारतन्त्रा संसारचक्रगतये परमेश्वराय तस्मै नमो दुरवबोध विहारतन्त्रा संसारचक्रगतये परमेश्वराय श्रीशुकोवाच विप्रीत्य निप्रतिभिप्रायं स यादवः सर्वेशमनुज्ञाता पुनर्यदुपुरीमगात् ससंस रामकृष्णाभ्यां धृतराष्ट्रा विचेष्टिता पाण्डवान् प्रति कौरव्या यदर्थं प्रेषितः स्वया स्वस्ति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्याम् पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे एकोनपञ्चाशत्तमोऽध्यायः श्रीकृष्णार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। बोलिए भागवत भगवान की।